अथ प्रथमकाण्डे तृतीयः प्रश्नः प्रारम्भः। ॐ देवस्य त्वा सवितुः प्रसवेऽश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यामाददेभिरिरसि नारिरसि परिलिखितगुं रक्षः परिलिखिता अरातय इदमहगुं रक्षसो ग्रीवा अपि कृन्तामि योऽस्मान् द्वेष्टि यञ्च वयं द्विष्म इदमस्य ग्रीवा अपि कृन्तामि दिवे त्वान्तरिक्षाय त्वा पृथिव्यै त्वा शुन्धतां लोकः पितृषदनो यवोऽसि यवयास्मद्वेषो यवयारातीः पितृणागुं सदनमस्युद्दिवग्स्तभा नान्तरिक्षं वृणपृथिवीन्द्रुगुं हद्युतानस्त्वा मारुतो मिनोतु मित्रावरुणयोर्ध्रुवेण धर्मणा ब्रह्मवनिं त्वा क्षत्रवनिगुं सुप्रजावनिगुं रायस्पोषवनिं पर्यूहामि ब्रह्मदृगुंह क्षत्रन्दृगुंह प्रजान्दृगुंह रायस्पोषन्दृगुंह घृतेन द्यावा पृथिवी आपृणेथामिन्द्रस्य सदोऽसि विश्वजनस्य छाया परित्वा गिर्वणो गिर इमा भवन्तु विश्वतो वृद्धायुमनुवृद्धयो जुष्टा भवन्तु जुष्टय इन्द्रस्य स्यूरसीन्द्रस्य ध्रुवमस्यैन्द्रमसीन्द्राय त्वा रक्षोहनो बलगहनो वैष्णवान् खनामीदमहं तं बलगमुद्वपामि यन्नः समानो यमसमानो निचखानेदमेनमधरं करोमि यो नः समानो यो समानो रातीयति गायत्रेण छन्दसा बबाढो बलगः किमत्र भद्रं तन्नौ सह विराडसि सपत्नः सम्राडसि भ्रातृव्यः स्वराडस्यभिमातिः विश्वाराडसि विश्वासान्नाष्ट्रानागुं हिन्ता रक्षोहनो बलगहनः प्रोक्षामि वैष्णवान् रक्षोहनो बलगहनो वनयामि वैष्णवान् यवोऽसि यवयास्मद्वेषो यवयाराती रक्षोहनो बलगहनो वस्तृणामि वैष्णवान् रक्षोहनो वलगहनोऽभिजुहोमि वैष्णवान् रक्षोहणौ वलगहनावुपदधामि वैष्णवी रक्षोहणौ वलगहनौ पर्यूहामि वैष्णवी रक्षोहणौ वलगहनौ परिस्तृणामि वैष्णवी रक्षोहणौ वलगहनौ वैष्णवी बृहन्नसि बृहद्ग्रावा बृहतीमिन्द्राय वाचं वद विभूरसि प्रवाहणो वह्निरसि हव्यवाहनश्वात्रोऽसि प्रचेतास्तुथोऽसि विश्ववेदा उशिगसि कविरङ्घारिरसि बम्भारिरवस्युरसि दुवस्वाञ्छुञ्झूरसि मार्जालीयः सम्राडसि कृशानुः परिषद्योऽसि पवमानः प्रतक्वासि नभस्वानसंमृष्टोऽसि हव्यसूदऋतधामासि सुवर्ज्योतिर्ब्रह्मज्योतिरसि सुवर्थामाजोऽस्येकपादहिरसि बुध्निजो रौद्रेणानीकेन पाहि मा आग्ने पिपिर्हि मा मामाहि गुंसीः त्वगुं सोमतनो गृद्भ्यो द्वेषोऽभ्योऽन्यकृतेभ्य उरुयन्तासि वरूथुग् स्वाहा जुषाणो अप्तुराज्यस्य वेतु स्वाहा यन्नो अग्निर्वरिवः कृणो त्वयं मृधः पुरयेतु प्रभिन्दन् अयगुं शत्रून् जयतु जर्हृषाणोऽयं वाजं जयतु वाजसातौ उरुविष्णो विक्रमस्वोरुक्षयाय नः कृधि घृतं घृतयोनेऽपि बप्रप्रयज्ञपतिन्तिर सोमो जिगातिगातु विद्देवानामेति निष्कृतमृतस्य योनिमासदमदित्याः सदोऽस्यदित्याः सद आसीदैषवो देवसवितः सोमस्तगुं रक्षध्वम् मा बोदभदे तत्त्वगुं सोमदेवो देवानुपागा इदमहं मनुष्यो मनुष्यान् सह प्रजया सह रायस्पोषेण नमो देवेभ्यः स्वधा पितृभ्य इदमहं निर्वरुणस्य पाशा सुवरभिविख्येषं वैश्वानरं ज्योतिरग्ने व्रतपते त्वं व्रतानां व्रतपतिरसि या मम तनूस्त्वय्यभूदियगुं सामयि या तव तनूर्मय्यभूदेषा सा त्वयि यथा यथन्नौ व्रतपते व्रतिनोर्व्रतानि अत्यन्यानगान्नान्यानुपागामर्वाक्त्वा परैरविदं परोवरैस्तन्त्वा जुषे वैष्णवं देवयज्ञायै देवस्त्वा सविता मध्वानत्वोषधे त्रायस्वैनग्स्वधिते मैनगुं हिगुंसीर्दिवमग्रेण मालेखीरन्तरिक्षं मध्येन माहिगुंसीः पृथिव्या सम्भव वनस्पते शतवलुषो विरोह सहस्रवलुषा विवयगुं रुहेम यन्त्वा यज्ञस्वधितिस्तेति जानः प्रणिनाय महते सौभगायाच्छिन्नो रायः सुवीरः पृथिव्यै त्वान्तरिक्षाय त्वा दिवे त्वा शुन्धतां लोकः पितृषदनो यवोऽसि यवयास्मद्वेषो। यवयारातीः पितृणागुं सदनमसि स्वावेशोऽस्यग्रे गाने तृणां वनस्पतिरधित्वा स्थास्यति तस्य वित्ताद्देवस्त्वा सविता मध्वानक्तु सुपिप्पलाभ्यस्त्वौषधीभ्य उद्दिवग्स्तभानान्तरिक्षं वृणपृथिवीमुपरेण दुर्गुंह ते ते धामान्युष्मसीगमध्ये गावो यत्र भूरिशृङ्गा अयासः अत्राह तदुरुगायस्य विष्णोः परमं पदमवभाति भूरेः विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य युज्यः सखा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिवीव चक्षुराततं ब्रह्मवनिं त्वा क्षत्रवनिगुं सुप्रजावनिगुं रायस्पोषवनिं पर्यूहामि ब्रह्मदृगुंह क्षत्रं दृगुंह प्रजां दृगुंह रायस्पोषं दृगुंह परिवीरसि परित्वा दैवीर्विशो व्ययन्तां परीमगुं रायस्पोषो यजमानं मनुष्या अन्तरिक्षस्य त्वा सा नाववगूहामि इषेत्वोपवीरस्युपो देवान् दैवीर्विशः प्रागुर्वह्निरुषिजो बृहस्पते धारया वसूनि हव्याते स्वदन्तान् देवत्वष्टर्वसुरण्वरेवतीरमध्वमग्नेर्जनित्रमसि वृषणौ स्थ उर्वश्यस्यायुरसि पुरोरवाघृते नाप्ते वृषणं दधाथां गायत्रं छन्दोऽनुप्रजायस्व त्रैष्टुभञ्जागतं छन्दोऽनुप्रजायस्व भवतन्नः समनसौ समोकसावरेपसौ मा यज्ञगुं हिगुं सृष्टं मा यज्ञपतिं जातवेदसौ शिवौ भवतमद्यनः अग्नावग्निश्चरति प्रविष्ट ऋषीणां पुत्रो अधिराज एषः स्वाहाकृत्य ब्रह्मणा तेजो विमा देवानां मिथुयाकृद्भागधेयम् आददऋतस्य त्वा देवः विःपाशेनारभेधर्षा मानुषाणद्भ्यस्त्वौषधीभ्यः प्रोक्षाम्यपां पेरुरसि स्वात्तञ्चित्सदेवगुं हव्यमापो देवी स्वदतैनगुं सन्ते प्राणो वायुना गच्छतागुं संयजत्रैरङ्गानि संयज्ञपतिराशिषा घृतेनाप्तौ पशुन्त्रायेथागुं रेवतीर्यज्ञपतिं प्रियधा विशतोरो अन्तरिक्षसजोर्देवेन वातेनास्य हविषस्मना यजसमस्य तनुवा भव वर्षीयो वर्षीयसि यज्ञे यज्ञपतिन्धाः पृथिव्याः सम्पृजः पाहि नमस्त आतानानर्वा प्रेहि घृतस्य कुल्यामनुसह प्रजया सह रायस्पोषेणापो देवी शुद्धायुवः शुद्धायूयं देवागुम् ऊर्ध्वगुं शुद्धा वयं परिविष्टाः परिवेष्टारो भो भूयास्मान् वाक्त आप्यायतां प्राणस्त आप्यायतां चक्षुस्त आप्यायता श्रोत्रन्त आप्यायतां याते प्राणान् क्षुब्जगामया चक्षुर्या श्रोत्रं यत्ते क्रूरं यदा स्थितं तत्त आप्यायतां तत्त एतेन शुद्धतां नाभिस्त आप्यायतां पायुस्त आप्यायतागुं शुद्धाश्चरित्राश्च मद्भ्यः शमोषधेभ्यः शं पृथिव्यै शमहोभ्यामोषधे त्रायस्वैनग्स्वधिते मैनगुं हिगुंसी रक्षसां भागोऽसीदमहगुं रक्षोधमन्तमो नयामि योऽस्मान् द्वेष्टियं च वयं द्विष्म इदमेन मधमन्तमो नयामि शेत्वा घृतेन द्यावा पृथिवी प्रोर्णवाथामच्छिन्नो राजः सुवीर उर्वन्तरिक्षमन्विः वायो वीहि स्तोकानागस्वाहोर्ध्वनभसं मारुतं गच्छतम् सन्ते मनसा मनः सम्प्राणेन प्राणो जुष्टं देवेभ्यो हव्यं घृतवत्स्वाहैन्द्रः प्राणो अङ्गे अङ्गे निदेध्यदैन्द्रोपानो अङ्गे अङ्गे विभो भुवद्देवत्वष्टर्भूरि ते सगुं समेतु विषुरूपायत्सलक्ष्मानो भवथ देवत्रायन्तमवसे सखायोनुत्वा माता पितरो मदन्तु श्रीरस्यग्निस्त्वा श्रीरा श्रीणात्वापः समरिणन् वातस्य त्वाध्रज्यै पूष्णोर्गृह्या अपामोषधीनागुं रोहिष्यै घृतं घृतपावानः पिबत वसां वसापावानः पिबतान्तरिक्षस्य हविरसि स्वाहा त्वान्तरिक्षाय दिशः प्रदिश आदिशो विदिश उद्दिश स्वाहा दिग्भ्यो नमो दिग्भ्यः समुद्रं गच्छ स्वाहान्तरिक्षं गच्छ स्वाहा देवगुं सवितारं गच्छ स्वाहा होरात्रे गच्छ स्वाहा मित्रावरुणो गच्छ स्वाहा सोमं गच्छ स्वाहा यज्ञं गच्छ स्वाहा छन्दागुंसि गच्छ स्वाहा। द्यावा पृथिवी गच्छ स्वाहा नभो दिव्यं गच्छ स्वाहाग्निं वैश्वानरं गच्छ स्वाहाभ्यस्त्वौषधीभ्यो मनो मेहार्दियच्छ तनून् त्वचं पुत्रन्नप्तारमशीयशुगसितमभिशोच योऽस्मान् द्वेष्टि यञ्च वयं द्विष्मो धाम्नो धाम्नो राजन्नितो वरुणनो मुञ्च यदापो अग्निया वरुणेति शपामहे ततो वरुणनो मुञ्च। हविष्मतीरिमा आपो हविष्मान् देवो अध्वरो हविष्मागुम् आविवासति हविष्मागुम् अस्तु सूर्यः। अग्नेर्वोपन्नगृहस्य सदसि सादयामि सुम्नाय सुम्निनीः सुम्ने मा धत्तेन्द्राग्नयोर्भागधेयीस्थमित्रावरुणयोर्भागधेयीस्थ विश्वेषां देवानां भागधेयीस्थ यज्ञे जागृता। हृदे त्वा मनसे त्वा दिवे त्वा सूर्याय त्वोर्ध्वमिममध्वरं कृधि दिवि देवेषु होत्रायच्छ सोमराजन्नेह्यवरोह माभेर्मा संविक्था मा त्वा हि गुंसिषं प्रजास्त्वमुपावरोह प्रजास्त्वामुपावरोहन्तु शृणोत्वग्निः समिधाहवं मे शृण्वन्त्वापोधिषणाश्च देवीः शृणोतग्रावाणो विदुषो नु यज्ञगुं शृणोतु देवः सविताहवं मे। देवीरापो अपान्नपाद्य ऊर्मिरह विश्य इन्द्रियावान्मदिन्तमस्तं देवेभ्यो देवत्रा धत्त शुक्रगुं शुक्रपेभ्यो येषां भागस्थ स्वाहा। पारिशिरस्य पापां रुद्रगो समुद्रस्य वोक्षित्या उन्नये यमग्ने पृत्सुमर्त्यमावो वाजेषु यञ्जुनाः स यन्ता शश्वतीरिषः। त्वमग्ने रुद्रो असुरो महो दिवस्त्वगुं शर्धो मारुतं वृक्षयीशिषे त्वं वातैररुणैर्यासि शङ्गयस्त्वं पूषा विधतः पासि मुत्मना। आवो राजानमध्वरस्य रुद्रगुं होतारगुं सत्ययजगुं रोदस्योः अग्निं पुरातनयित्नो रचित्ताद्धिरण्यरूपमवसे कृणुध्वम् अग्निर्होता निषसादाय जीयानुपस्थे मातुः सुरभापुलोके। युवा कविः पुरुनिष्ठऋता वा धर्ता कृष्टीनामुतमध्य युद्धः साध्वीमकर्देववीतिन्नो अद्य यज्ञस्य जिह्वामविदामगुह्याम् स आयुरागात् सुरभिरवसानो भद्रामकर्देवहूतिन्नो अद्य अक्रन्ददग्निस्तनयन्निवद्यौः क्षामारेरिहद्विरुधः समञ्जन् सद्यो जज्ञानो विहीमिद्धो अख्यदा रोदसी भानुना भात्यन्तः त्वे वसूनि बुर्वणीकहोतर्दोषावस्तोरेरिरे यज्ञियासः क्षामेव विश्वा भुवनानि यस्मिन् सगुं सौभगानि दधिरे पावके तुभ्यन्ता अङ्गिरस्तमविश्वाः सुक्षितयः पृथक् अग्ने कामाय येमिरे अश्यामतं काममग्ने तवोत्यश्याम रयिगुं रयिवः सुवीरम् अश्यामवाजमभिवाजयन्तोऽश्यामद्युम्नमजराजरन्ते श्रेष्ठं यविष्ठभारताग्ने द्युमन्तमाभरा वसो पुरुस्पृहगुं रयिं सश्विदानस्तन्यतूरोचनस्था अजरेभिर्नानदद्भिर्यविष्ठः यः पावकः पुरुतमः पुरूणि पृथून्यग्निरनुयाति भर्वन् आयुष्टे विश्वतो दधदयमग्निर्वरेण्यः पुनस्ते प्राण आयति परायक्ष्मगुं सुवामिते दुर्दा अग्ने हविषो जुषाणो घृतप्रतीको घृतयो निरेधि घृतं पीत्वा मधुचारुगव्यं पितेव पुत्रमभिरक्षतादिमं तस्मै ते प्रतिहर्यते जातवेदो विचर्षणे अग्ने जनामि सुष्टुतिं दिवस्परिप्रथमं जज्ञे अग्निरस्मद्वितीयं परिजातवेदाः तृतीयमप्सु नृमणा अजस्रमिन्धान एनञ्जरते स्वाधीः शुचिः पावकवन्द्योऽग्ने बृहद्विरोचसे त्वं घृतेभिराहुतः दृशानो रुक्म उर्व्याव्यद्यौ दुर्मर्षमायुश्रगेरुचानः अग्निरमृतो अभवद्वयोभिर्यदेनन्द्यौरजनयत्सुरेताः आयदिशे नृपतिं तेज आनक्षुचिरेतो निषिक्तन्द्यौरभीके अग्निः युवानग्स्वाधियं जनयत्सूदयच्च स तेजीयसा मनसा त्वोत उत शिक्षस्व पत्यस्य शिक्षोः अग्नेरायो नृतमस्य प्रभूतौ भूयामते सुष्टुतयश्च वस्वः अग्ने सहन्तमाभरद्युम्नस्य प्रासहारयिं विश्वायश्च ऋषणीराभ्यासा वाजेषु सासहत्। तमग्ने पृतनासह गुं रयिगुं सहस्व आभर। त्वगुं हि सत्यो अद्भुतो दाता वाजस्य गोमतः। उक्षान्नाय वशान्नाय सोमपृष्ठाय वेधसे। स्तोमैर्विधेमाग्नये पद्माहि सूनो अस्यद्मसद्वा चक्रे अग्निर्जनुषाज्मान्नं। सत्वन्न ऊर्जसन ऊर्जन्था राजे वजेरवृकेक्षेष्यन्तः। अग्न आयूगुं शिपवस आसुवोर्जमिषञ्जनः। आरे बाधस्वदुच्छुनाम् अग्ने पवस्वस्वपा अस्मे वर्चस्सुवीर्यं। दधत्पोषकुं रयिं मयि। अग्ने पावकरोचिषा मन्द्रया देवजिह्वया। आदेवान् पक्षि यक्षि च सनः पावकदीदिवोऽग्ने देवागुं इहावः। उपयज्ञगुं हविश्चनः। अग्निः कविः शुचिरोचत आहुतः। उदग्ने शुचयस्तव शुक्रा भ्राजन्त ईरते। तव ज्योतिगश्यर्चयः। प्रथमकाण्डे तृतीयः प्रश्नः समाप्तः। ओ।